ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभः निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अथ मन्त्रपशपाञ्जलि। हरिः ॐ जगनेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नः तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसय्यसाहिने नमो वयं वैष्णवणाय कूर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैष्णवणो ददातु। कुबेराय वैष्णवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्टमय्यं राज्यं महाराज्यमाधिपत्यमयं शमन्तपर्यायी स्यात् सार्वभौमः। शरवायशः अन्तादपराधप्रतिभ्य एकराडितिः तदप्ये श्लोकोऽभिगीतो मरुतः परिवेष्टार मरुतस्यावसनग्रहे अनिवीक्षतस्य कामप्रेरविश्वादेवः सभासदेतिः। हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। हरिः ॐ तत्पुरुषाय विद्महे श्रीमहादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। नानासुगन्धिपुष्पाणि यथा कालोद्यभवानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वरः।